అందరికీ నమస్కారం భక్తి సంగీతానికి స్వాగతం నా పేరు శారదా కామేశ్వరి అన్నమాచార్య రచన కలిగే మాకునిది కైవల్యం కలకాలము హరికథ శ్రవణము కలిగే మాకునిది కైవల్యం कलकालमुहरि कदा श्रवणमो अचिन्त्यम् अद्भुतम् आनन्दम् प्रचुरं दिव्यं पावनं सुचरित्रं श्रुतिशोभितम् अचलं बिदिवो दिवो हरिकीर्तनं सुचरित्रं श्रुतिसाभितम् अचलं बिदिवो दिवो कलिगे माकुनिदि निरतं नित्यम् निखिलशुभकरं दुरितं हरं भवदूरं परममङ्गलं भावातीतं करिवरदं निजकैङ्कर्यं परममङ्गलं भावातीतम् परिवरदं निजकैङ्कर्यं कलिगमागुनिधि सुलभं सुकरं शोकनाशनं फलदं ललितं भयहरणम् कलितं श्रीवेङ्कटपतिशरणं जलजोदरुनि नित्यस्तोत्रं कलितं श्रीवेङ्कटपतिशरणं जलदोदरुनि नित्यस्तोत्रं कलिगे कलिगमाकुनिधि कैवल्यं कलकालमु हरिकधा श्रवणं माकुनिदि कैवल्यं कलकालमु हरिकथा श्रवणमु